चिदानंद रूपाय विश्वोत्पत्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयम् नमः। यं प्रव्रजन्तमनुपेतमपेत कृत्यं द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तरोभिनेदु तं सर्वभूत हृदयं मुनिमानतोऽस्मि। अथ अष्टमोऽध्याय सप्तमस्कन्द अष्टमोऽध्याय नारद उवाच अथ दैत्यसुता सर्वे श्रुत्वा तदनुवर्णितम् जगृहुर्निरवध्यत्वात् नैव कुर्वन् मुशिक्षितम् अथाचार्यसुतस्तेषाम् बुद्धिमेकान्त संस्थिताम् आलक्ष्य भीतस्त्वरितो राज्ञ आवेदयज्जताम् श्रुत्वा तदप्रियम् दैत्यो दुःसहम् तनयानयम् कोपावेश चलद्गात्रः पुत्रम् हन्तुम् मनो दधीम् खित्त्वा पुरुषया वाचा प्रह्लाद मतदर्हणम् आहेक्षमाणः पापेन तिरश्चीनेन चक्षुषाम् प्रश्रयावनतम् दान्तम् बद्धञ्जलिमवस्थितम् सर्पः पदाहत इव स्वसन् प्रकृतिदारुणम् हे दुर्विनीत मन्दात्मम् कुलभेदकराधम स्तब्धम् मत्सासन धृतम् स्तब्धम् मत्सासनोधूतम् नेशे त्वाद्यजमक्षयम् क्रुद्धस्य यस्य कम्पन्ति त्रयोः लोकाः महेश्वराः तस्य मे वीतवन्मूढ शासनम् किम्बलोद्यगाः। प्रह्लाद उवाच न केवलम् मे भवतश्च राजन् सवैवलम् बलिनाम् चापरेषाम् परे वरेमि स्थिरजङ्गमायि ब्रह्मादयो येन वसम् प्रणीताः स ईश्वरः काल उरुक्रमोषा वोजः सह सत्त्वबलेन्द्रियात्मा स एव विश्वम् परमः स्वशक्तिभिः सृजत्यवत्यक्ति गुणत्रये सह जह्यासुरम् भावमिमम् त्वमत्मनः समम् मनो दत्त न सन्ति विद्विषः ऋतेदितादात्मन उत्पत स्थितातम् तद्धीयनन्तस्य महत्समर्हनम् तस्योन्पुरा सन्न विजित्य लुम्बतो मन्यन्त एके स्वजितादिषोदश जितात्मनोज्ञस्य समस्तदीनाम् साधो स्वमो प्रभवाकुतः परि। हिरण्यकश्य गुर्वाचम् व्यक्तम् त्वम् मर्तूकामोऽसि योऽति मात्रम् विकत्तसे मुमूर्षूणाङ्गि मन्दात्मम् ननोऽस्युर्विप्लवागिरम् जस्त्वया मन्दभाग्योक्तो मदन्यो जगदीश्वरः वासो यदि स सर्वत्र कस्मात् स्तम्भे न दृश्यते सोऽहम् विकथमानस्य शिरः काया धरामिति। गोपायेत हरित्वाद्य जस्ते शरणमीप्सितम् एवम् दुरुगतैर्मुहुरर्दयम् नृषा सुतम् महाभागवतम् महासुरः खड्गम् प्रकृयोत पतितो वरासनात् स्तम्भम् तताडातिबल स्वमुष्ठिनाम् तदैव तस्मिन् निनदोति भीषणो बभूवयीनाण्डकटामस्फुटत् यम् वै स्वधिष्ण्योपगतम् त्वजादय श्रुत्वा स्वधामाप्ययमङ्गमेनिरि स विक्रमन् पुत्रवधे सुरोजसा निशम्य निर्हादमपूर्वमद्भुतम् अन्तःसभायाम् न ददर्श तत्पदम् वितत्र सूर्येण सुरारियूथपाहम् सत्यम् विधातुम् निजभृत्यभासितम् व्याप्तिम् च भूते स्वखिलेषु चात्मनः अदृश्यतात्यद्भुतरूपमुद्वहन् स्तम्भे सभायाम् न मृगम् न मानुषम्।
स सत्त्वमेनं परितो विपश्यन् स्तंभस्य मध्यादनु निर्जिहानम् नायं मृगो नापि नरो विचित्र मोहो किमेतं नृमृगेन्द्ररूपम् मीमांसमानस्य समुत्थितो क्रतो नृसिंहरूपस्तदलं भयानकम् प्रतप्त चामी करचण्डलोचनम् स्फुरच्छटाखे सरजृम्भितानम् करालदंशं करवालचञ्चल क्षुरन्त जिह्वं भ्रुकुटी मुकोल्वणम् स्तब्धोर्धकर्णम् गिरिकन्दराद्भुत व्याप्ताश्च नासं हनुभेदभीषणम् दिवि स्पृशत कायमधिगपीवर ग्रीवोरुवक्ष स्थलमल्प मध्यमम् चन्द्रांशु गौरैर्सुरितं तनोरुहै विश्वभुजानि कसतन्तकायुधम् दुरासदं सर्वनिजेतरायुध प्रवेग विद्रावित दैत्य दानवम् प्रायेण स्मेयं हरिणोरुमायिनां बध स्मृतोर्नेन समुद्यतेन एवं ब्रुवं स्वाव्रपतद्गदायुध नदन् सिंहं प्रति दैत्यकुञ्जर अलक्षितोऽग्नौ पतितः पतङ्गमो यथा नृसिंहो जसीशोऽसुरास्तदा न तद्विचित्रं खलुत्सत्वधामनि स्वतेजसा यो नो पुरा पिबद्धमा ततोऽभिपद्याभ्यनन् महासुरो रुषा नृसिंहं गदयोरुभिगया तं विक्रमन्तं सगदं गदाधरो महोरगं तार्क्ष्यसुतो यथा क्रयित् स तस्य हस्तोत् कलितस्तदासुरो विक्रीडतो यत् बदहीर्गरुत्पद असाध्व मन्यन्त ऋतौ कसोमरा घनच्छदा भारत सर्वधीष्णपा तन्मन्यमानो निजवीर्य सङ्कितम् यद्धस्तमुक्तो नृहरिं महासुरम् पुनस्तमासज्जत खड्ग चर्मणि प्रगृह्य वेगेन जितश्रमो मृदे तं स्वेन वेगं सतचन्द्रवर्पभिर् चरन्त मच्छिद्रमुपर्जदो हरी कृत्वाट्टहासं खरमोस्वलोल्वणम् निमीलिताख्यं जगृहे महाजव विश्वस्फुरन्तं ग्रहणातुरङ्गरीर्व्यालो तथा कुङ्कुलिसाख्यतद्वचम् ऋतुर्द्वायुरापात तदार लीलया नखैर्यथायिङ्गरुडो महाभिषम् सङ्ग्रम्भ दुष्प्रेक्ष्य करालोचनम् व्याप्ताननान्तं विलिहन् स्वजिह्वया अश्रूग्लवाक्तारुण केशरानो यथान्त्रमाली विपवद्यया हरिः नखङ्कुरुत पातित हृत्सरोरुहम् विसृज्य तस्यानुचरानुदायुधान् अहं समन्तान् नखशस्त्रपाश्निभिर्म दुर्दण्डयुतोऽनुपतां सहस्रश षटावधूता जडदा परापतन् ग्रहाच तद्दृष्टि विमुष्टरोचि स अम्भोदय स्वासहता विचूक्षुर्निर्घातवीता दिगिभा विचूक्षुषु द्यौस्तच्छटोत्क्षिप्त विमान सङ्कुला प्रोत्सर्पथक्वाच पदाति पीडिता शैलाः समुत्पेतुरमुत्सरङ्गसा तत्तेजसा कं ककुहो नरेशिरी ततः सभायामुपविष्टमुत्तमीम् नृपासने संभृत तेजसं विभुम् अलक्षित द्वैरथमत्यवमर्षणम् प्रचण्ड वक्त्रम् नववाद कश्चनम् निशम्य लोकत्रयमस्तकत्स्वरम् तमादिदैत्यम् हरिणा हतम् हृदि
प्रहर्षवेगोद कलिदाननामु प्रसून वर्षैर्बभृषु सुरस्त्रिय तदा विमाना बलिभिर्नवस्थलं दिदृक्षतां संकुलमासनाकिनां शुरानकादुन्दुभयो तज्जग्रिरे गन्धर्वमुख्या ननृतुर्जगुस्त्रिय तत्रोपवज्रियं तत्रोपव्रज्य विबुधा ब्रह्मेन्द्र गिरिशादय ऋषय पितर सिद्धा विद्याधर मुहुरगा मनव प्रजानां बदयो गन्धर्वाप्सरसा गन्धर्वाप्सरतारणां यक्षाः किं पुरुषा तात वेताळाः सिद्ध किन्नराः ते विष्णु पार्षदाः सर्वे सुनन्द कुमुदादय मूर्ध्नि बद्धाञ्जलिपुटा आसीनं तीव्रतेजसम् ईरीरे नरसार्दूलं नाति दूरचरा पृथगम् ब्रह्मोवाचम् नतोऽस्तनन्ताय दुरन्धसक्तये विचित्र वीर्याय पवित्र कर्मणि विश्वस्य सर्गस्थिति संयमान् गुणिः स्वलीलया संगते व्यमात्मनि श्रीरुद्रुवाच कोपकाल जुगम् तस्ते हतो यमसुरोल्पकः तत्सुतम् पायुपश्रुतम् भक्तं ते भक्तवत्सलम् इन्द्रोवाच प्रत्यानीताः परम भवता त्रायता न स्वभागा दैत्याक्रान्तम् हृदय कमलम् त्वद्गृहम् प्रत्यबोधि कालग्रस्तं क्रियदिदमहो नाथ शुश्रूषतां ते मुक्तिस्तेषां नहि वो मता नारसिंहा परिकि ऋषयोऽसु त्वं नस्तपः परममत्त ददा त्वदेजो येनेदमादिपुरुषात्मगतम् ससरज तद् विप्रलुप्तम मुनाद्यत्वरण्यपाल रक्षा गृहीत वपुषा पुनरन्वमंस्ता पितरौ श्राद्धानि नो दिवभुजे प्रसवम् तनूजैर्दत्तानि तीर्थ समयेऽप्यपि भवति लम्बुर्तस्योदरान्न कविधिर्नव पाद ज आर्थत तस्मै नमो नृहरये खिल धर्म गोत्री सिद्धा यो नो गतिं योग सिद्धामसाधुर्हारसीद्योग तपो बलेन नानादर्पं तं नके निर्दवार तस्मै तुभ्यं प्रणताः स्मो नृसिंह विद्याधरा ऊचु विद्यां पृथग् धारणयानुराद्धां न्यसेदग्नो बलवीर्यदृप्तः स येन सङ्ख्ये पशुबद्धतस्तं माया नृसिंहं प्रणता स्म नित्यं नागा ऊचु येन पापेन रत्नानि स्त्रीरत्नानि हृतानि न तद्भक्ष्यः पाठनेनासां तत्तानन्द नमोऽस्तुते मनव ऊचु मनवोभयं तव निदेशकारिणो दितीजेन देव परिभूत सेतव भवता कलस उपसंहृतः प्रभो करवामते किमनुसाधि किङ्करान् प्रजापते ऊचु प्रदेशा वयं ते परेशा विसृष्टा नयेन प्रजा वैर्सृजामो निषिद्धा स एष त्वया भिन्न भक्त्यानुसेते जमन् जगन्मङ्गलम् सत्त्वमूर्ते अवतार गन्धर्वाचु वयं विभूते नटनाट्यगायक येनात्मसाद्वीर्यबलौजसा कृता स एष नीतो भवता तसादिमम् किमुत्पथस्थ कुशलाय कल्पति
चारणाउतुम हरे तवांगे पंकजम भवाब वर्गमा सिदा यदेद साधुरुत्सय स्पसत्वया सुरः समा ससमाविदं यक्षाउतुम वयमनुचर मुख्याः कर्मभीते मनोगैर् स्थायिः दितिसुतेन प्रापिता बाहतत्वम् स तु जनपरितापम् तत्कृतम् जनजानताते नरहरौपसिनीतः पञ्चदाङ् पञ्चविंश किं कुरुषावचु वयम् किं कुरुषास्त्वन्तु महापुरुष ईश्वर अयं कुपुरुषो नष्टो धिक्कृतः साधुभिर्जदा वैतालिकाऊतु सभासु सत्रेषु तवा मलंजसु गीत्वा सपर्जां मतिं लभामहे यस्तां व्यनैषीद् वृषभेश दूर्जनो दिष्ट्या हतस्ते भगवन्यतामय किन्नराऊचु वयमीश किन्नरगणास्तवानुगादिते जेन दितिजेन विष्टिममुनानुकारिता भवता हरे सवृजिनो वसादितो नरसिंहनाथ विभवाय नो भव विष्णु पार्षदाऊचु अद्वैतद्धरिणरूपमद्भुतं ते दृष्टं नः शरणद सर्वलोक शर्म सोऽयं ते विधिकर ईश विप्रसप्त तस्येदं निधन मनुग्रहाय विद्महम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुसरिते दैत्यराजवधे नृसिंहस्तवो नाम अष्टमोऽध्याय हरिः शरणम्।